ॐ श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहर्दिवं दोष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र भ्वादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे ऊनषष्टितमः पाठः अथवा नवपञ्चाशत्तमः पाठः गतपाठः प्रवृत्तः। तत्र निषेधति ततः अपि पूर्वं सेदति इति धातुः सेधति निषेधति सेधति नि इति उपसर्गं योजयामः यदि तर्हि निषेधति, अन्यथा सेधति इति क्रियापद पुरस्कारेण अथवा इति क्रियापदं स्वीकृत्य तत्र षत्वचर्चा काचित् अस्माभिः कृता। वस्तुतः सात्पदाद्योः इत्यनेन सूत्रेण तत्र षत्वस्य निषेधः प्राप्तः भवति। सोऽयं निषेधः यथा न प्रवर्तेत तदर्थं तत्र कानिचन सूत्राणि उक्तानि। तत्र गतपाठे विशिष्य षत्वप्रकरणे पठितानां केषाञ्चन सूत्राणां मध्ये अस्माभिः तत्र स्तम्भेश्च इति सूत्रगतः विचारः कृतः। तत्र सौत्रस्य स्तम्भ इति धातोः सस्यशः स्यात् इति अर्थः दृष्टः। ततः च प्रकृते योगविभागः कुतः नाम सतिरप्रतेः इति स्तम्भेः इति च एकमेव सूत्रं कुतो न कृतम् इति चेत् योगविभागः उत्तरार्थः इति तत्र उक्तम्। किञ्च अप्रतेः इति नानुवर्तते इति। एवं खलु स्तम्भ इत्यस्य अनुवर्तनम् अवाच्यालम्बन इत्यत्र भवतु, स्तम्भेः इति सूत्रे च अप्रतेः इत्यस्य अनुवर्तनं न भवेत्। यस्मात् बाहुप्रतिष्टम्भविवृद्धमन्युः इत्यादयः प्रयोगाः तत्र प्रतिष्टम्भ इति प्रयुक्तम्। तत्र प्रतिपूर्वकात् अपि परतः विद्यमानस्य स्तम्भ इत्यस्य षत्वं भवतु। तदर्थं तत्र नाम योगविभागः अतीव विचिन्त्य सूत्रकारेण कृतः वर्तते इति। ततः अवाच्यालम्बनाविदूर्ययोः इति सूत्रम् अस्माभिः पठितं। तत्र अवात् स्तम्भेः एतयोः अर्थयोः नाम आलम्बन अविदूर्यार्थयोः षत्वं स्यात् इति अर्थः दृष्टः। ततः वेश्च स्वनमभोजने इति सूत्रम् अग्रिमं पठितम्। अवाच्यालम्बनाविदूर्ययोः इत्यस्य अवष्टम्भति इत्यादीनि उदाहरणानि अस्माभिः दृष्टानि। यष्टिम् अवष्टभ्य तिष्ठति इति आश्रयार्थे आविदूर्यार्थे अवष्टब्धा गौः इति च। ततः वेश्च समभोजने इति सूत्रं पठितम्। व्यवाभ्यां व्यवाभ्यां वि अपि च अव इति एताभ्यां स्वनदेः सस्यशः स्यात् भोजने इति अर्थः दृष्टः। एवं खलु तत्र विष्णवति विष्वणति अवष्वणति अवष्वणति एवं विष्वणति अवष्वणति इति रूपद्वयम् अस्माभिः ज्ञातं। स्वं धातुः तत्र भवति। ततः
परिनिविभ्यः सेवसितसयसिबु सः सुटस्तु स्वञ्जाम् इति सूत्रं पठितम्। तस्य अर्थः दृष्टः। परिनिविभ्यः परेषाम् येषां सस्यशः स्यात् इति। अस्य च परिषेवते, निषेवते, विषेवते इत्यादीनि उदाहरणानि अस्माभिः दृष्टानि। ततः उपसर्गात् सुनोति सुपति इत्यस्य उदाहरणम् अधुना मूले यद् आगत्य उक्तं निषेधति तदस्माभिः पूर्वमपि साधितं, यथाक्रममपि साधितम्। ततः प्राक्सितादव्यवायेऽपि इति सूत्रं पठितं। तस्य अर्थः दृष्टः। सेवसित इत्यत्र सित् शब्दात् प्राक् सद्यः एव सूत्रं यत् पूर्वं पठितं तत्र ये सुनोत्यादयः तेषाम् अड्व्यवायेऽपि षत्वं स्यात् इति। प्राक्सितादव्यवायेऽपि इत्यस्य अर्थः दृष्टः। न्यषेधत्, न्यषेधीत्, न्यषेधिष्यत् इत्यादीनि उदाहरणानि तत्र दृष्टानि। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। सुनोत्यादय इति उपसर्गात् सुनोति इत्यादिसूत्रोपात्ता इति शेषः तेषामिति पञ्चदशानामित्यर्थः। न्यषेधत् इति अकारेण व्यवहितत्वात् इणः परत्वाभावात् प्राप्तौ वचनम् अभ्यशृणोदिति अपि उदाहार्यम् इति एतावान् विषयः व्याख्यायां च स्पृष्टः इति अस्माभिः तत्र गतपाठे पठितम्। अयञ्च भुवादिप्रकरणस्य ऊनषष्टितमः पाठः अस्माकं क्रमे प्रवृत्तः। ततः अधुना तावत् भुवादिप्रकरणस्य अस्य षष्टितमः पाठः अस्माकं क्रमे आरब्धो भवति। अत्र अस्माभिः अग्रे सूत्रं पठनीयं वर्तते। स्थादिष्वभ्यासेन चाभ्यासस्य इति। अस्य सूत्रस्य पदच्छेदः आदौ द्रष्टव्यः। तत्र स्थादिषु इति प्रथमं पदं सप्तम्यन्तं पदं भवति। सप्तमी विभक्तेः बहुवचनान्तं भवति। एवं खलु स्था आदिः येषां ते स्थादयः तेषु स्थादिषु एवं विग्रहः अत्र ज्ञातुं शक्यः। अभ्यासेन इति तृतीया विभक्तेः एकवचनान्तं रूपं भवति, पदं भवति। ततः च इति अग्रिमं पदं भवति, तच्च अव्ययं भवति। ततः अभ्यासस्य इति षष्ठ्यन्तं पदं भवति। षष्ठीविभक्तेः एकवचनान्तं भवति। व्याख्याता कथयति अभ्यासेन इति तृतीयान्तं, नाम सूत्रे अभ्यासेन इति तृतीयान्तं वर्तते इति भावः। ततः प्राक्सिताद् इत्यनुवर्तते। एवं खलु प्राक्सितादड्व्यवायेऽपि इत्यस्य अनुवर्तनं सूत्रस्य अत्र भवति। एवं खलु ततः तत्र अन्यच्च प्रकृते तदेव अपदान्तस्य मूर्धन्यः इत्यस्य अनुवर्तनं नाम अधिकारो भवति। इणकोः इत्यस्मात् इणः इत्यनुवर्तते। सः साढः सः इत्यस्मात् सः इत्यपि अनुवर्तते। भवतु। तदाह व्याख्याता कथयति तदाह प्राक्सितादिति मूलं द्रष्टव्यम्। तत्र उक्तं खलु प्राक्सितादड्व्यवा नाम नैव प्राक्सितात् इति एवं रीत्या सूत्रस्य अर्थकथनं
कुर्वन्नस्ति खलु ग्रन्थकारः। प्राक्सितात् स्थादिषु अभ्यासेन व्यवायेऽपि षत्वं स्यात् इति। व्याख्याता अग्रे कथयति उपसर्गात् सुनोति सुवति इति सूत्रे स्था धातुमारभ्य नाम प्राक्सितात् इत्यस्य अर्थस्पष्टतां कुर्वन्नस्ति। उपसर्गात् सुनोति सुवति इत्यादि सूत्रं पठितं खलु। इति सूत्रे स्था धातुमारभ्य नाम स्था इति धातोः आरभ्य परिनिविभ्यः सेवसित् इति इत्यत्र सितशब्दात् प्राक् सद्यः एव सूत्रं यत् 70तमं पठितं तत्र सित इति शब्दात् पूर्वं ये धातवः उपात्ताः नाम ये धातवः तत्र पठिताः गृहीताः तेषु दशसु इत्यर्थः। ते कति वर्तन्ते? 10 वर्तन्ते। भवन्तः गणनां कुर्वन्ति चेदपि 10 सन्ति ते। सम्यक् कथयति मूले पश्यन्तु सूत्रार्थं प्राक्सितात् स्थादिषु अभ्यासेन न प्राक्सितात् स्थादिषु स्था इत्यतः आरभ्य परिनिविभ्यः सेवसित् इत्यत्र सित इति शब्दात् पूर्वं इत्येतेषु अभ्यासेन व्यवाये अपि षत्वं स्यात् इति। एवं खलु स्थादिषु अभ्यासेन अभ्यासस्य एवं किल। येषामेव च अभ्यासस्य नाम अग्रे इतोपि वाक्यान्तरमपि अस्ति सूत्रार्थस्य तद्विषये अग्रे कथयिष्यति। अस्तु मूले इदानीं नाम व्याख्यामादौ पश्यामः। व्याख्याता यदा सूत्रार्थस्य वाक्यान्तरम् अस्मान् प्रवेशयिष्यति तदा एव प्रवेक्ष्यामः। आदौ व्याख्याता किं कथयन्नस्ति पश्यामः। कथयति निषिषेधः इत्यादौ अभ्यासात् परस्य निषिषेधः इत्यत्र अभ्यासः कः? वस्तुतः नि इति उपसर्गः यदि नास्ति तर्हि सिषेधः इति अस्ति। लिटः प्रयोगः साधितः अस्माभिः एवं खलु। तत्र अभ्यासात् परस्य सस्य अभ्यासः कः वर्तते? सि। ततः परतः वर्तते से इत्यस्य स। अभ्यासात् परस्य सस्य अभ्यासव्यवहितत्वेन उपसर्गात् परत्वाभावात् अप्राप्तौ वचनम्। एवं वस्तुतः नि उपसर्गं स्वीकृत्य एव अत्र विचारं कुर्यामः। नाम सिसेध इति अस्ति। षत्वादपि पूर्वं यदा वयं लिटः सर्वां प्रक्रियाम् अत्र निर्वहामः तदा सिसेध इति स्थितिः भवति। एवं खलु। सिसेध तत्र नि उपसर्गः अपि योजितः निसिसेध एवं खलु। निसिसेध इत्यवस्थायाम् इदानीम् उपसर्गात् सुनोति सुवति इत्यादिना षत्वं खलु वक्तव्यं वा न वा? कस्य? अभ्यासात् परतः विद्यमानः वर्तते से इति नाम द्वितीयः खण्डः। लिटि द्वित्वं क्रियते खलु। तत्र द्वित्वानन्तरं यः द्वितीयः खण्डः तत्र अस्ति से इति यत्र एकारः अपगन्तलोपगुणम् आदाय लब्धः वर्तते। तस्य से इत्यस्य यः सकारः वर्तते तस्य सकारस्य उपसर्गात् सुनोति सुवति इत्यादिना सूत्रेण षत्वं भवितुं नार्हति। कुतः? यतोहि उपसर्गः कः? नि। एवं खलु। नि अपि च से इत्यनयोः मध्ये अभ्यासेन व्यवधानं कृतम् अस्ति। अभ्यासः कः? सि पूर्वोऽभ्यासः निसिसेध इत्यत्र। अतः उपसर्गात् सुनोति सुवति इत्यनेन प्रकृते षत्वं भवितुं नार्हति। अतः उच्यते किं? प्राक्सितात्
स्थादिषु अभ्यासेन व्यवायेऽपि षत्वं स्यात्। तर्हि नि से इत्यनयोः मध्ये अभ्यासेन अर्थात् सि इत्यनेन व्यवधाने कृते सत्यपि, नाम अभ्यासेन पूर्वोऽभ्यासः अभ्यासेन व्यवधानं कृतमस्ति चेदपि षत्वं भवेत्। तदेव किमर्थमिदं वचनमारब्धं नाम उपसर्गात् सुनोति सुपति इत्यनेन अभ्यासेन व्यवाये सति तेन व्यवधानमत्र आसीत् इति कृत्वा अभ्यासेन व्यवाये सत्यपि तत्र षत्वं न प्राप्यमाणम् आसीत्। अतः इदं सूत्रमारब्धं। तदेव उक्तम्, उपसर्गात् परत्वाभावात्, नाम से इत्यस्य उपसर्गात् परत्वं नास्ति। उपसर्गात् परत्वं यस्य वर्तते सः अस्ति अभ्यासः। अप्राप्तौ वचनं, नाम षत्वस्य अप्राप्तौ इदं वचनमत्र आरभ्यते इति भावः। सम्यक्। आं, तर्हि एतावता किं स्थितिः, का स्थितिः आयाता? निषिषेध इति। परन्तु प्रयोगः कः अपेक्षितः? निषिषेध, अभ्यासस्यापि षत्वं तत्र अपेक्षितं, नाम अभ्यासस्थस्यापि सकारस्य षत्वं तत्र अपेक्षितं वर्तते। सम्यक्। अग्रे उच्यते, ननु निषिषेध इत्यादौ अभ्यासस्थसकारस्य उपसर्गात् सुनोति इत्यनेन एव सिद्धत्वात् अभ्यासस्य इति व्यर्थम्। एवं खलु? यतोहि सूत्रस्य अस्माभिः एतावानेव भागः एतावता पठितः। स्थादिषु अभ्यासेन तावदेव। अभ्यासस्य इति कुतः उच्यते? एवं खलु? तत्रैव विप्रतिपत्तिः प्रकट्यते आदौ पूर्वपक्षेण। यद्भोः निषिषेधः इत्यत्र अभ्यासस्य षत्वं खलु कर्तव्यं, तत्तु उपसर्गात् सुनोति सुपति इत्यनेनैव सिद्ध्यति खलु। अतः तेनैव सिद्धत्वात् अभ्यासस्य इति व्यर्थम्। अभ्यासस्य इति अत्र पदं कुतः पठनीयं, किं तस्य प्रयोजनम् इत्याशङ्क्य नियमार्थम् इत्याह। नाम सिद्धे सति आरभ्यमाणः विधिः नियमाय भवति, नाम नियमार्थं वर्तते। कः नियमः इति चेत् येषामेवेति मूले अवलोक्यताम्। द्वितीयं वाक्यं सूत्रार्थस्य। येषामेव चाभ्यासस्य न तु सुनोत्यादीनाम् इति। अभ्यासस्य चेत् एतेषामेव, नाम ये एते परिगणिताः स्थादिषु अभ्यासेन चाभ्यासस्य इत्यत्र ये परिगणिताः, स्था इत्यतः आरभ्य सितशब्दात् प्राक् ये वर्तन्ते, तेषामेव अभ्यासस्य षत्वं न तु सुनोत्यादिनां। तदेव कथयति खलु, अभ्यासस्थसकारस्य चेत् षत्वं तर्हि स्थादिदशानामेव इत्यर्थः। एवं खलु? तदेव मूले उक्तम्, येषामेव च अभ्यासस्य न तु सुनोत्यादीनाम् इति कथयति। एवञ्च षु प्रेरणे इति कश्चन धातुः, तत्र अभिसुषूषति इत्येव प्रयोगः भविष्यति। एवं खलु? सुसूषति इत्यस्य प्रयोगः। कथयति अत्र अभ्यासस्य न षत्वम्। अभ्यासः कः वर्तते? सु इति वर्तते। सन्नन्तः प्रयोगः एषः। अभ्यासः सु इति वर्तते, तस्य षत्वं न भवति। अभ्यासात् परस्य तु सस्य, नाम अभ्यासात् परस्य उत्तरखण्डः यः वर्तते, सु स इति यः वर्तते, अभिसुषूषति। एवं खलु? प्रकृते आम्, अभ्यासात् परस्य तु सस्य स्तौतिण्योरेव इति नियमान्नषत्वम् एवमेव अग्रे पठिष्यते। नाम प्रकृते सुसूषति इत्यत्र सु इति अभ्यासः वर्तते, उपसर्गः कः? अभि इति वर्तते। सम्यक्। सु इत्यस्य तु षत्वं न भवति। कुतः? नियमात्। नियमः कृतः कः? येषामेव च अभ्यासस्य, नाम स्था इत्यतः आरभ्य सितात् प्राक्
ये वर्तन्ते 10 तेषामेव अभ्यासस्य षत्वम्, अन्येषां न। अतः सुनोति सुधातुः तत्र नान्तर्भवति शु प्रेरण इति, एवं खलु। अतः अभिप्रेरयति इत्यस्मिन् अर्थे, अभिप्रेरयितुम् इच्छति इत्यस्मिन् अर्थे तत्र सन्नन्तः अयं प्रयोगः, अभिसुसूषति इति। अत्र तदेव सु इति यः वर्तते तस्य षत्वं न भवति उक्तनियमानुसारं। ततः परतः यः सु वर्तते तर्हि तस्य षत्वं कुतः न इति शङ्का जायेत खलु। इति चेत् कथयति अभ्यासात् परस्य तु सस्य नाम अभ्यासात् परतः यः सकारः वर्तते तस्य तु स्तौतिण्योरेव षण्यभ्यासात् इति अग्रे एकं सूत्रं पठिष्यते इति नियमात् न षत्वं, न इति नियमं पुरस्कृत्य तत्र षत्वं कर्तुं न शक्नुमः इत्युच्यते। तत्र स्तौतिण्योरेव षण्यभ्यासात् इत्यनेन किमुच्यते इति चेत् स्तौतेः ण्यन्तानाञ्च नाम अभ्यास इणः परस्य स्तौतिण्यन्तयोः एव सस्य शः स्यात् भूते स्यात् शभूते सनि नान्यस्य। शभूते नाम षत्वं प्राप्तवान् अस्ति यः सन् तस्य तादृशे सनि परतः नान्यथा, तत् अग्रे स्पष्टीभविष्यति। सम्यक् इति अस्ति विशेषः। किञ्च अभ्यासात् परस्य तु सस्य तत्र नियमः कृतः अस्ति स्तौतिण्योरेव षण्यभ्यासात् इति। एतत् सूत्रं पठित्वैव इदञ्च सूत्रम् अस्माभिः अग्रे पठिष्यते सन्नन्तादिषु। तत्सूत्रं पठित्वा अत्रत्यः विचारः पूर्णतया स्पष्टतां न गच्छति, अथवा तस्य सूत्रस्य अत्रैव वयं पूर्णतया अर्थचिन्तनं कुर्याम सोदाहरणं, तर्हि विषयः स्पष्टः भविष्यति यत् सु एतस्मात् अनन्तरं विद्यमानस्य सु इत्यस्य षत्वं कुतो न जातः, सकारस्य षत्वं कुतो न जातम् इति। परन्तु अयं तु विषयः स्पष्टः। प्रकृते अभि इत्यस्मात् परतः यः अभ्यासः वर्तते तस्य षत्वं न भवति, येषामेव नाम स्थादीनामेव अभ्यासस्य षत्वं न तु सुनोत्यादीनाम् इति नियमात्। अयं तु विषयः स्पष्टः। तस्मादपि परतः सु इत्यस्य कुतः षत्वं न भवति चेत् सद्यः स्तौतिण्योरेव इति नियमात्, नाम इदं सूत्रमेव वर्तते इति नियमात् षत्वं न भवति इति। तच्च अग्रे मूले एव अनुपदमेव च स्फुटीभविष्यति। सम्यक्। सद्यः एतत् सूत्रगतेन विचारेण अथवा एतत् सूत्रगतः यः विचारः सूत्रार्थपरकः विचारः अलन्तेन उदाहरणं पश्यामः। उदाहरणं मूले दत्तमेव खलु अस्माभिः साधितमपि किल। निशिषेधः निशिषधतुः इति। पश्यन्तु, नि इति उपसर्गात् परतः अभ्यासः वर्तते, तेन व्यवाये सत्यपि सेधः अथवा सिधतु इत्यत्र सकारस्य षत्वं भवति, अभ्यासस्यापि षत्वं भवति। सम्यक्। एतदुदाहरणद्वयम् अस्माभिः नाम अनयोः एकम् उदाहरणं व्याख्यायां चर्चितमेव, निशिषेधः इत्यादि। मूले अपि तत्र स्पष्टः एव अस्ति विषयः। सम्यक् इति वर्तते अत्र कश्चन विशेषः। अधुना अत्र अग्रिमं सूत्रं वयं पठामः। अग्रे सूत्रं वर्तते सेधतेर्गतौ इत्यस्ति। तत्र सेधतेः इति एकं पदं वर्तते, षष्ठ्यन्तमिदं पदं भवति, षष्ठीविभक्तेः एकवचनान्तं भवति। गतौ इति सप्तम्यन्तं भवति, सप्तमी विभक्तेः एकवचनान्तं भवति। सम्यक्। तत्र प्रकृतसूत्रं प्रति किम् अनुवर्तते इति द्रष्टव्यम् अस्ति।
इदम् अपि आष्टमिकमेव सूत्रं। व्याख्याता कथयति नरपर इत्यतः न इत्यनुवर्तते। नरपरसृपिसृजि स्पृशि स्पृहि स्पृहि सवनादीनान् इति सूत्रात् न इति अनुवर्तते इति भावः। सम्यक्। इणकोः इत्यतः इणः अपदान्तस्य मूर्धन्यः इति अधिकारः सहेसाडस्सः इत्यतश्च सः इत्यस्य अनुवर्तनम् अस्त्येव। एवं खलु। व्याख्याताग्रे किं कथयति? आम्, साक्षात् उदाहरणे प्रविशति। सूत्रार्थमादौ पश्यामः। मूले पश्यन्तु। गत्यर्थकस्य सेधतेः षत्वं न स्यात्। गत्यर्थकः यः तत्र सिद्ध धातुः वर्तते, अस्माभिः शिधगत्याम् इति धातुः पठितः खलु 47 इतः पूर्वं। तद्विषये एव इदमुच्यते। सेधतेः षत्वं न स्यात् इति भावः। एवं खलु। कथयति गङ्गां विसेधति इत्यर्थः वर्तते। मूले पश्यन्तु। गङ्गां विसेधति कोऽर्थः? गच्छति इत्यर्थः। व्याख्याता कथयति गच्छति इत्यर्थः। गङ्गां गच्छति इति अर्थः वर्तते। अत्र गत्यर्थकः अस्ति धातोः, गत्यर्थः अस्ति धातुः। अतः कथयति इह उपसर्गात् सुनोति इति षत्वं न भवति। एवं खलु। वीति उपसर्गः वर्तते, तेन षत्वं प्राप्तं, परन्तु न भवति। अग्रे कथयति अनन्तरस्येति न्यायेन उपसर्गात् सुनोति इत्यस्य एव अयं निषेधः। एवं खलु। अनन्तरस्य विधिर्वा भवति, प्रतिषेधो वा भवति। अयं न्यायः असकृत् गतप्रकरणेषु श्रुतः। तद्धितेषु वा शब्दाधिकारे वा समासेषु वा अनन्तरस्य गतिर्वा भवति, प्रतिषेधो वा कथयति इति न्यायेन उपसर्गात् सुनोति इत्यस्य एव अयं निषेधः। तस्य एव अयं निषेधो भवति। कः? सेधतेर्गतौ। एवं खलु। तृतीयाध्यायस्य 65तमं सूत्रं किम्? उपसर्गात् सुनोति सेवति। इदं त्रयोदशोत्तरं शततम्। अनन्तरस्य नाम समीपस्थस्य इत्यर्थः। एवं किल। तर्हि उपसर्गात् सुनोति इत्यस्य एव अयं निषेधः, न तु आदेशप्रत्ययोः इत्यस्य अपि। एवं खलु। तत्र आदेशप्रत्ययोः इति सूत्रम् उपसर्गात् सुनोति इत्यतः पूर्वं खलु उच्यते। 95तमं तत् सूत्रं भवति। तर्हि अनन्तरत्वं कस्य वर्तते? उपसर्गात् सुनोति नाम एतस्य सेधतेर्गतौ इत्यस्य समीपस्थम् उपसर्गात् सुनोति इति वर्तते। आदेशप्रत्ययोः इति नास्ति। अतः तस्य निषेधकम् इदं सूत्रं नास्ति इति भावः। एवं खलु। तेन नाम तस्य किं फलं? सिषेध इत्यादौ आदेशप्रत्ययोः इति षत्वं भवत्येव। अतीव मुख्यः विषयः अस्ति। एवं खलु। अन्यथा एतेन गत्यर्थकस्य सेधतेः इत्यस्य सिषेधः इत्यत्र लिटि अपि निषेधः क्रियेत। सिसेध इति अनिष्टं रूपं स्यात्, परन्तु तत्र तु षत्वम् अपेक्षितमेव। तत्र षत्वम् अपेक्षितमिति कृत्वा परिभाषा आगत्य उपतिष्ठते। किम्? अनन्तरस्य विधिर्वा भवति, प्रतिषेधो वा। अनन्तरस्य नाम समीपस्थस्य सेधतेर्गतौ इत्यस्मै सूत्राय तदेव उपसर्गात् सुनोति इति समीपस्थं भवति आदेशप्रत्ययोः इत्यस्यापेक्षया। यतोहि आदेशप्रत्ययोः इति उपसर्गात् सुनोति इति सूत्रात् इतोपि कानिचन सूत्राणि पृष्ठे वर्तते इति। अथवा केभ्यश्चित् सूत्रेभ्यः पृष्ठे वर्तते। अग्रे उच्यते शिधुः इति। तर्हि एतावता महती काचित् चर्चा षत्वविषये अस्माभिः कृता। एवं खलु। एषा चर्चा अग्रे च तत्र स्मर्तव्या, अपि च अपेक्षा भविष्यति। व्याख्याता स्वयं च, ग्रन्थकारः व्याख्याता च उभावपि स्वयम् अस्मान् स्मारयिष्यतश्च। अग्रे कथयति
शिधुः इति नाम मूले धातुः, अग्रिमः धातुः आरब्धः। शिधुः शास्त्रे माङ्गल्ये च। इतः पूर्वं कः धातुः पठितः? शिधः गत्याम्। अयं धातुः शिधुः गत्याम्। व्याख्याता कथयति ननु वाक्यसङ्घविशेषात्मकस्य शास्त्रस्य अक्रियारूपत्वात् कथं धात्वर्थत्वम् इत्यतः शास्त्रं शासनं। शास्त्रं नाम शासनं। शासु अनुशिष्टिः, अनुशिष्टिः। विविच्य ज्ञापनम् अनुज्ञापनं वा शासनम् इति उच्यते, एवं खलु। अतः प्रकृते अक्रियारूपत्वं शास्त्रस्य भवति इति कृत्वा प्रकृते धात्वर्थत्वं कथं सम्भवति इति न शङ्कनीयम्। अत्र शास्त्रं नाम शासनम् इत्यत्र धात्वर्थत्वम् अस्ति एव किल, एवं खलु। माङ्गल्ये च इत्युक्तं खलु, व्याख्याता कथयति माङ्गल्यं तु शुभकर्म, एवं किल। शुभकर्मणः नाम भवति माङ्गल्यम् इति। अग्रे कथयति शिधगत्याम् इति वद अस्यापि रूपाणि। नाम शिधगत्याम् इत्यस्य यानि रूपाणि अस्माभिः साधितानि तद्वद अस्यापि रूपाणि भवन्ति, वा न वा? तर्हि कथं? नाम प्रथम तत्र लटि रूपाणि कथम् इति चेत् तत्र सेधति, सेधतः, सेधन्ति, वा न वा? ततश्च सेधसि, सेधथः, सेधथ, सेधामि, सेधावः, सेधामः इत्यादीनि रूपाणि भवन्ति। सम्यक्। तत्र लिटि कथं रूपाणि? सिषेधः, सिषिधतुः, सिषिधुः। मध्यमपुरुषे सिषेधिथ, सिषिधथुः, सिषेध, सिषेध, सिषिधिव, सिषिधिम, एवं खलु। सिषिधिव, सिषिधिम। सम्यक्। व्याख्याता कथयति अधुना तत्र नाम एकवारम् अयं तु विषयः एकवारं स्पष्टीकृतः। कः? शिधगत्याम् इतिवदेव अस्यापि रूपाणि भवन्ति धातोः। उदित्करणस्य च अग्रे प्रयोजनं ज्ञास्यते, उक्तमपि अस्ति व्याख्यात्र पूर्वं। श्वीदितो नैव, तत्तु ईदितां विषये अस्ति खलु। ऊदितो नैव, स्वरिति सूति सूयित् धूयोदितो वा इति इत्यादीनि प्रयोजनानि अग्रे पठिष्यन्ते। अस्तु, कथयति तत्र वलादावार्धधातुके नित्यम् इति प्राप्ते। वलादिः आर्धधातुकः यदा परतः भवति तदा तदेव आर्धधातुकस्य इडवलादेः इत्यनेन नित्यतया इट् प्राप्तः भवति। परन्तु वलादावार्धधातुके सर्वत्रापि नित्यतया इट् नापेक्षितः। अतः तत्र वलादावार्धधातुके परतः तत्सूत्रम् इदानीमेव पठ्यमानमस्ति। नाम उदितत्वस्य फलम् ऊदित्वस्य फलम् अग्रिमसूत्रेणैव उच्यमानं वर्तते। सम्यक्। अतः विकल्पेन इडागमार्थं नाम बलादेः आर्धधातुकस्य विकल्पेन इडागमार्थं सूत्रं तत्र आरभ्यते। तच्च वर्तते एवं। कथं? स्वरति, व्याख्याता इङ्गितं करोति स्वरति। मूले पश्यन्तु, स्वरति सूति सूयति धूयोदितो वा इति इत्यस्ति प्रकृते। सूत्रस्य पदच्छेदः द्रष्टव्यः। स्वरति सूति सूयति धूयोदितः इति एकं पदं वर्तते, एवं खलु। इदञ्च पञ्चमी विभक्तेः एकवचनान्तं भवति। वा इति अव्ययपदं भवति। साप्तमिकम् इदं सूत्रं भवति, एवं खलु। कथं विग्रहः? समस्तपदस्य स्वरतिश्च सूतिश्च सूयतिश्च धुञ्च ऊदिच्च
स्वरति सूति सूयति धूञोदितः धूञोदित् समाहारद्वन्द्वः तस्मात् स्वरति सूति सूयति धूञोदितः एवं रीत्या विग्रहः उच्यते। ततः व्याख्याता कथयति आर्धधातुकसेड्बलादेः इत्यनुवर्तते। सम्यक्, यतोहि तदपि साप्तमिकं सूत्रम् इदमपि समीपे एव भवति इति कृत्वा विग्रहविषये अपि कथयन् स्वरति सूति सूयति धूय ऊदित् ऊत् इति येषां ते उदितः ते ऊदितः अथवा ऊत् इति यस्य सः ऊदित् एवम्। अतः बहुव्रीहिगर्भसमाहारद्वन्द्वः अत्र वर्तते। कथयति येषां समाहारद्वन्द्वात् पञ्चमी एकवचनं तदुक्तमेव फलितमाह स्वरत्यादेरिति मूलसूत्रार्थावलोक्यताम्। स्वरत्यादेः कति सन्ति? स्वरति सूति सूयति धूञ एते चत्वारः एवं खलु। स्वरति सूति सूयति धूञ चत्वारः वर्तन्ते। स्वरत्यादेः ऊदितश्च परस्य एवं किल। ऊदित्यः धातुः वर्तते, यथा अस्माकं सविधे लब्धः एव वर्तते। कः? शिधुः। तत्र ऊकारस्य उपदेशे जनुनासिक इत्यनेन इति संज्ञा भवति, शिधः इत्येव अवशिष्यते। धात्वादेः शस्सः इत्यनेन च सकारस्य षकारस्य सकारादेशः च क्रियते। ततः कथयति तदेव नाम ऊदितश्च परस्य वलादेः आर्धधातुकस्य इडुवा स्यात् विकल्पेन इट्। आर्धधातुकस्य इडवलादेः इत्यनेन नित्यतया यः इडागमः प्राप्तः सः विकल्पेन भविष्यति। अतः तदेव शिधगत्याम् इति धातोः यथा रूपाणि साधितानि तत्र तत्र यत्रापि इट् दृष्टः अस्माभिः वलादेः आर्धधातुकस्य इडागमः तत्र यत्रापि दृष्टः तत्र विकल्पेन इडागमः एतेन सूत्रेण बोध्यः। सम्यक् इति सूत्रस्य अर्थः। कथयति स्वरति इति स्रुधातोः शपानिर्देशः व्याख्याता धातून् परिचाययति। स्वरति इति स्रुधातोः शपानिर्देशः कृतः वर्तते। स्वरति शपापि ष्टिपापि। अग्रे सूतीति सूयतीति च लुग्विकरणस्य षण्विकरणस्य च सुधातोर्निर्देशः। नाम स्वरति इति शपानिर्देशः कृतः त्रिकोऽर्थः। नाम भुवादिगणे पठितः यः स्रुधातुः तस्य विषये उच्यते। अपि च सूति सूयति इति उच्यते खलु। सूति इति लुग्विकरणस्य नाम लुक् यस्मिन् नाम लुक् विकरणं लुगेव विकरणं यस्मिन् गणे भवति। कः सः गणः? अदादिगणः एवं खलु। तदेव कथयति लुग्विकरणस्य सूयति शनानिर्देशः कृतः। अतः षण्विकरणस्य नाम दैवादिकः धातुः। षण्विकरणस्य च सुधातोर्निर्देशः। सम्यक्। एवञ्च शूप्रेरणे इति तौदादिकस्य न ग्रहणम् इति अवधानं कर्तव्यं। तस्य ग्रहणं नास्ति अत्र। धूयकम्पने स्वादिः क्रियादिश्च यतोहि तत्र विशेषेण धूय इति उक्तं खलु। तत्र स्तिपा अथवा श्नुप्रत्ययेन अथवा श्ना इति विकरणप्रत्ययेन वा निर्देशः न कृतः वर्तते। अतः तत्र स्वादिगणस्थः अपि ग्राह्यः क्रियादिगणस्थः अपि ग्राह्यः। कथयति ञकारानुबन्धनिर्देशात् नाम ञकारः तत्र अनुबन्धः पठितः सूत्रे। धूविधूनने इत्यस्य न ग्रहणम्। अपरोपि धातुः वर्तते धूविधूनने, सः अत्र न गृह्यते। कथयति इट्सनि वा इत्यतः वा इत्यनुवर्तमाने वा ग्रहणम् लिङ्सिचोर्विकल्पनिवृत्त्यर्थम् इति भाष्यम्। भाष्ये उक्तं वर्तते इट्सनि वा इत्यतः वा इति इत्यस्य अनुवृत्तिः भवत्येव खलु, तथापि प्रकृते वा ग्रहणं कृतं। किमर्थं? सिद्धे सति
कुतः वा ग्रहणं व्यर्थं खलु इति चेत् सिद्धे सति आरभ्यमाणः विधिः अथवा आरभ्यमाणम् इदं पदं नियमाय अस्ति वा इति पदं। कुतः लिङ्सिचोः लिङ्गः सिचः लुङि चिलेः स्थाने सिच् भवति विकल्पनिवृत्त्यर्थं तत्र वलादेः आर्धधातुकस्य इडागमस्य विकल्पः न तत्र नित्यतयैव भविष्यति एवं खलु विकल्पनिवृत्त्यर्थम् इति भाष्यमिति भाष्ये उक्तं वर्तते। तत्र विकल्पः नास्ति इति तस्य विकल्पस्य निवृत्त्यर्थम् अत्र वाग्रहणं कृतं वर्तते इति भाष्यकारः सूत्रकारस्य अभिप्रायम् अस्मान् बोधयति। सम्यक् अग्रे कथयति एवञ्च थलि इडभावपक्षे द्वित्वादौ सिसेधथ इति स्थिते एवं खलु नाम प्रथम लिटि अपि प्रथमपुरुषे परिवर्तनं नास्ति। कथं रूपाणि सिषेध सिषिधतुः सिषिधुः अत्र वलादिः आर्धधातुसंज्ञकः यः कोऽपि परतः नास्ति इति कृत्वा इडागमप्रसङ्गः एव नास्ति। थलिपरतः नाम सिपः स्थाने यत्र थलादेशः भवति सः आर्धधातुसंज्ञकोऽपि वर्तते लिट् च इत्यनेन। यद्यपि आर्धधातुसंज्ञकस्तु सर्वोऽपि वर्तते परन्तु थल् इति तादृशः आर्धधातुसंज्ञकः यः वलादिरपि वर्तते एवं किल। तदेव कथयति थलि इडभावपक्षे नाम यस्मिन् पक्षे इड् न भवति इट् यस्मिन् पक्षे भवति तत्र तु सिषेधिथ इति रूपं तु साधितमेव अस्ति अस्माभिः परन्तु इडभावपक्षे किं रूपम् इति चेत् तद् कथयति सिषेधथ इति स्थिते तत्र अग्रे किमपि कार्यं कर्तव्यं वर्तते सिषेद्ध इति रूपं साधनीयं वर्तते। तदर्थं सूत्रम् अग्रे पठ्यते। सूत्रं वर्तते झषस्तथोऽर्थोऽथः इति। सम्यक् अतः सूत्रस्य प्रकृते अर्थः द्रष्टव्यः। तत्र झषः इति नाम आदुपदच्छेदः द्रष्टव्यः। तत्र झषः इति प्रथमं पदं भवति तदिदं पञ्चमी विभक्तेः एकवचनान्तं भवति झषः इति। पञ्चमी एव किल आम् पञ्चमी सद्यः भवतु पञ्चमी पश्यामः। द्वितीयं पदं तथोः इति षष्ठ्यन्तं वर्तते। तृतीयं पदं धः इति प्रथमान्तं भवति। चतुर्थं पदम् अधः इति पञ्चम्यन्तं भवति। तथोः इत्यत्रापि विग्रहः ज्ञेयः इत्यत्र विग्रहः अस्ति। कथं तत् व्याख्याता अपि कथयिष्यति। आदौ कथयति व्याख्याता झष इति पञ्चमी तथोः इत्यस्य विग्रहं कथयति तश्च थच इति द्वन्द्वः तथौ एवं खलु तश्च थच थौ तथौ द्वन्द्वसमासः इतरेतरयोगद्वन्द्वः। अग्रे कथयति तकारादकारः उच्चारणार्थः तकारात् परतः यः अकारः वर्तते सः उच्चारणार्थः अस्ति भोः इति। अर्थात् थ एतद्वर्णद्वयमेव अत्र विवक्षितं वर्तते इति भावः। तकारथकारयोः इति लभ्यते। अग्रे धः इति पदमस्ति खलु तद्विषये कथयति धः इति प्रथमा एकवचनं वा न वा। अकारः उच्चारणार्थः एवं किल। प्रकृते यः अकारः सः केवलः उच्चारणार्थः वर्तते। ध इति व्यञ्जनमेव तत्र विवक्षितम्। अग्रे उच्यते धकारः इति लभ्यते एवं किल। अधः इति षष्ठ्यन्तं तत्रापि विग्रहः ज्ञेयः खलु। न धाः अधाः तस्मात् अधः एवं विग्रहः उच्यते। तदेव धा धातु भिन्नस्य इति लभ्यते। यथा विश्वपा इत्यस्य षष्ठ्यां किं रूपं विश्वपः एवं किल। तद्वत् अधः इत्यस्य षष्ठी विभक्तेः एकवचने अधः इति रूपम् अत्र विवक्षितं वर्तते एवं किल।
कथयति धातुभिन्नस्य इति लभ्यते। सम्यक्। धातुभिन्नस्य, धातुभिन्नस्य इति न, धातुभिन्नस्य। धातुसन्दर्भे तत्कार्यं न भवति यत् कार्यं सूत्रेण इति न उच्यते। किम् उच्यते तत्तु द्रष्टव्यम् अधुना। तदाह झषः परयोः, झष्त्वमिति सूत्रार्थः अवलोक्यताम्। झषः परयोः, झष् प्रत्याहारे केयन् वर्णाः अन्तर्भवन्ति इति वयं जानीमः। झषः परयोः तथोः नाम तकारस्य थकारस्य च धः स्यात् नाम धकारादेशः भवति, न तु दधातेः इति। एवं खलु। झषः परयोः तकारथकारयोः धः स्यात्, परन्तु न तु दधातेः इत्युक्तं खलु। कोऽर्थः नाम सः तकारः स च थकारः धातोः परः न स्यात्। यतोहि धातोः अपि कदाचित् आकारस्य लोपः भवति। ध इति झष् प्रत्याहारे अन्तर्भवति। अतः तस्मात् परतः विद्यमानस्य तकारस्य थकारस्य च धकारादेशः न भवति, अन्यत्र भवति। यदि झषः परतः तकारः वा थकारः वा वर्तते तर्हि तस्य तकारस्य तस्य थकारस्य वा स्थाने धकारः भवति इति भावः। एवं खलु। अस्माकं सविधे का स्थितिः लब्धा वर्तते? सिसेधद्ध मानव तां स्थितिमेव पुनः स्वीकृत्य पुनः कथयन्नस्ति व्याख्याता। सिसेधद्ध इति स्थिते झलान् झषि इति प्रथमधकारस्य दकारे नाम सिसेधद्ध इतः पूर्वं स्थितिः वस्तुतः का आसीत्? सिसेध थ इति स्थितिः खलु आसीत्। यतो सिपः स्थाने थल् इति आदेशः कृतः, थलः थ अवशिष्यते। तस्य थकारस्य स्थाने धकारः आगतः, अतः सिसेध ध। तदनन्तरं यथा सुध्युपासे इत्यत्र झलान् झषि इत्यनेन पूर्वधकारस्य दकारः कृतः खलु, तद्वत् प्रकृते अपि प्रथमधकारस्य दकारे कथयति व्याख्या। प्रथमधकारस्य दकारे सिषेद्ध इति रूपमित्यर्थः। सिषेद्ध सिषेद्ध इति। सम्यक्। इडागम इति यस्मिन् पक्षे न भवति, इडागमः यस्मिन् पक्षे न भवति तत्र सिषेद्ध। इडागमपक्षे तु रूपं मूले उक्तमेव वर्तते, सिषेधिथ। एवं खलु। कथयति आम्। अन्यानि अपि रूपाणि व्याख्याता कथयन्नस्ति। तर्हि द्विवचने तु तथा नास्ति, नाम मध्यमपुरुषस्य द्विवचने तु तथा नास्ति खलु। तत्र तु सिषिधथुः बहुवचने तत्र अ इति भवति, सिषेध इत्येव रूपम्। उत्तमपुरुषस्य एकवचनेपि सिषेध तावदेव। वलादिः आर्धधातुकप्रकर्तुं नास्ति, अतः इडागमप्रसङ्गः नास्ति। द्विवचने तथा अस्ति। द्विवचने वलादिः आर्धधातुसंज्ञकः वस् इति परतः न, एवं वसः व इति आदेशः क्रियते खलु, व इति परतः वर्तते। बहुवचने च म इति अस्ति, तत्र रूपद्वयं तद्व्याख्यात्रा उच्यमानं वर्तते। इडः पक्षे सिषिधिव, इडभावपक्षे सिषिध्वा, एवं खलु। तदनन्तरं बहुवचने इडः पक्षे सिषिधिम, तदभावपक्षे सिषिध्म इति रूपद्वयं भवति इति। सम्यक् इत्यस्ति। अग्रे किं कथयति व्याख्याता। क्रादिनियमस्तु नेड्वशीति प्रक्रमात् नै प्रापितस्य एव अभावस्य निवर्तकः, न तु विभाषादिप्रापितस्यापि अनन्तरस्य इति न्यायात्। अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा भवति। क्रादिनियमश्च कः? सः अस्मिन्नेव
गणे अचिरेण अग्रे ऋतो भारद्वाजस्य इत्यादि सूत्रपठनसमये अचिरेण स्फुटीभविष्यति। सम्यक्। अतः सद्यः तद्विषये विस्तरेण न पठामः, परन्तु पङ्क्तिः सामान्येन अत्र अवगन्तव्या। किं क्रादिनियमस्तु नेड् वशी इति प्रक्रमा, नाम नेड् वशीकृति इति प्रक्रमात् नै प्रापितस्य एव अभावस्य निवर्तकः। नेड् वशीकृति इत्यादीनामेव निवर्तकः सः क्रादिनियमः भवति, न तु विभाषादिप्रापितस्य, नाम विकल्पादिना यः इडभावः पक्षे प्रापितः भवति तस्य निषेधकः न भवति। कुतः? अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा। यतोहि तत्र क्रादिनियमस्य समीपस्थः भवन्ति नेड् वशीकृति इत्यादयः अनन्तरतः विद्यमानः, नाम समीपस्थः, समीपत्वेन विद्यमानः एते भवन्ति, एवं खलु। तत्र स्वरति सूति धूयोदितो वा इति तु अनन्तरत्वं न भजते। अतः अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा भवति इति नियमात् क्रादिनियमः नेड् वशीकृति इत्यादीनामेव बाधकः भवति, तेषामेव निवर्तकः भवति। बाधकः इति न, निवर्तकः भवति, न तु स्वरति सूति इत्यादीनाम् अपि निवर्तकः भवति इति भावः। सम्यक्। नाम तेभ्यः एषा पङ्क्तिः उपयोगिनी वर्तते ये क्रादिनियमम् आदौ किञ्चित् जानन्ति, पठन्ति वा। तच्च सद्यः एतावता न चर्चितं वर्तते, अग्रे चर्चयिष्यते। अपेक्षितं चेत् वयं तत्र गत्वा ऋतो भारद्वाजस्य इत्यादीनां सूत्राणां पठनसमये पुनः अत्र आगत्य समन्वयनम् अपि कर्तुं शक्नुमः। सम्यक्। अग्रे कथयति इट्पक्षे आह सिषेधित, तत्तु साधितमेव खलु। ततः अनन्तरं विद्यमानानि रूपाणि अपि साधितानि। अतः इट्पक्षे आह इति आदौ वक्तव्यं व्याख्यात्रा। अस्तु, इट्पक्षे आह सिषेधित इति, एवं खलु। अस्तु, इदं सिद्धं, लिट्लकारः सिद्धः। तर्हि सर्वत्र न वलादेः आर्धधातुकत्वम्, आर्धधातुकत्वात् इडागमप्रसङ्गः यत्र यत्र वर्तते। लिटि तावत् मध्यमपुरुषस्य द्विवचनम्, उत्तमपुरुषस्य द्विवचनं बहुवचनं च। क्षन्तव्यं, मध्यमपुरुषस्य एकवचनम्, उत्तमपुरुषस्य द्विवचनं बहुवचनं च। यतोहि अत्र विद्यमानः आर्धधातुकसंज्ञकः प्रत्ययः वलादिरपि वर्तते, अतः। सम्यक्। ततः प्रकृते अग्रे किं कथयति इति पश्यामः। सेद्धेति, तत्र लुटः रूपं कथयन् अस्ति। कथयति लुट् तास् इडभावः, नाम स्वरति सूति सूयति धून्योदितो वा इत्यनेन यस्मिन् पक्षे इडागमः न भवति, एवं खलु। इडभावः डा, नाम तिपः स्थाने डा इति आदेशो भवति। टिलोपः तास् इत्यस्य डित्तसामर्थ्यात् अभस्यापि डेर्लोपः इत्यनेन डेर्लोपः भवति। गुणः धत्वं जष्ट्वं, धत्वं नाम का स्थितिः लभ्यते? सेध गुणः नाम पुगन्तरोपदगुणः, सेधता इति खलु स्थितिः लभ्यते। सेधता इत्यवस्थायां धत्वं झषस्तथोर्धोधः इत्यनेन सूत्रेण तकारस्य स्थाने धकारः। वानवः नैव, सत्यं धकारः। का स्थितिः जाता? सेधधा जष्ट्वम् अर्थात् झलान् जष्टषि इत्यनेन धकार, पूर्वधकारस्य स्थाने धकारः। सेदधा सेद्धा, सेद्धारौ सेद्धाराः इत्यादि, एवं खलु। तर्हि इडागमपक्षे रूपाणि सेद्धा सेद्धारौ सेद्धारः, एवं खलु। सेद्धासि सेद्धास्थः सेद्धास्थ, सेद्धास्मि सेद्धास्वः सेद्धास्मः। तदभावपक्षे सेधिता सेधितारौ सेधितारः सेधितासि सेधितास्थः सेधितास्थ सेधितास्मि सेधितास्वः सेधितास्मः। सम्यक्। ततः अग्रे
तदेव कथयन्नस्ति सेधितेति इट्पक्षे रूपं तदस्माभिः उक्तमेव। लृटि विशेषं कथयति, तत्र मूले रूपद्वयं पश्यन्तः स्मः वयं। सेत्स्यति सेधिष्यति, व्याख्यात्रापि उक्तं, तत्र इङ्गितं कृतं सेत्स्यति सेधिष्यति इति कथयति। लृटि सः अर्थात् सिद्ध सः न स्यः, सिद्ध स्यः, इड्विकल्पः नाम इटः विकल्पः भवति तावदेव। नाम इड्विकल्पः, इड्विकल्पपक्षे नैव, इडविकल्पे इडभावपक्षे सेत्स्यति इति रूपं कथं? सिद्ध स्यति इत्यवस्थायां गुणः सेधस्यति, एवं खलु? सेधस्यति इत्यत्र धकारः यः वर्तते तस्य खरिपरझलाञ्चरः इत्यनेन, नाम खरिच इत्यनेन चर्त्वा तकारः आगच्छति। सेत्स्यति सेत्स्यति इति रूपं सिद्धम्। समीचीनं। तर्हि सेत्स्यति सेत्स्यतः सेत्स्यन्ति सेत्स्यसि सेत्स्यथः सेत्स्यथ सेत्स्यामि सेत्स्यावः सेत्स्यामः, वा न वा? ततः इटः पक्षे सेधिष्यति सेधिष्यतः सेधिष्यन्ति सेधिष्यसि सेधिष्यथः सेधिष्यथ सेधिष्यामि सेधिष्यावः सेधिष्यामः इति इमानि रूपाणि च भवन्ति। सम्यक्। ततः तत्र अग्रे कः लकारः भवति? यद्यपि व्याख्यात्रा मूले च लुङ्लकारः आरब्धः वर्तते, परन्तु वयं लृटः अनन्तरं यः लकारः वर्तते तस्य लकारस्यापि चर्चां कुर्मः। कः लकारः? लोट् लकारः। कथं रूपाणि? तत्र लोटि आर्धधातुकसंज्ञकः लभ्यते वा? न खलु लभ्यते। लोटि यः कोऽपि आर्धधातुकसंज्ञकः नास्ति इति कृत्वा तत्र इडागमप्रसङ्गोऽपि नास्ति, इडागमप्रसङ्गः एव नास्ति, तर्हि तस्य विकल्पोऽपि कुतः? अतः कथं रूपाणि? सेधतु सेधतात्, एवं खलु? सेधतां सेधन्तु सेध सेधतात् सेधतं सेधत सेधानि सेधाव सेधाम। समीचीनं। तत्र लिङ्लकारः अपि तदेव, नाम सार्वधातुकलकारः एव भवति। आशीलिङ्लकारः तु आर्धधातुकत्वमपि भजते। सम्यक्। अतः लिङ्लकारे कथं रूपाणि? असेधत् असेधता असेधत् असेधताम् नैव, लिङ्लकारे खलु, लिङ्लकारः खलु। सेधेत् सेधेतां सेधेयुः सेधेः सेधेतं सेधेत सेधेयं सेधेव सेधेम, एवं खलु इति अनैव। परन्तु लोटः अनन्तरं लङ् न उक्तः खलु मया। लङ् अपि वक्तव्यः। लङ् अपि सार्वधातुलकारः एव खलु। असेधत् असेधताम् असेधन् असेधः असेधत्तम् असेधत असेधम् असेधाव असेधाम। इदानीं लिङ्लकारः सेधेत् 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 सेधेतां सेधेयुः सेधेः सेधेतं सेधेत सेधेयं सेधेव सेधेम। सम्यक्। तदनन्तरम् आशीलिङ्लकारः सिद्ध्यात् इति भविष्यति। सम्यक्। यकारः यात् इत्यस्य यकारः वल् प्रत्याहारेण अन्तर्भवति, अतः इटः प्रसङ्गः अत्रापि नास्ति। अतः सिद्ध्यात् सिद्ध्यास्तां सिद्ध्यासु सिद्ध्या सिद्ध्यास्तं सिद्ध्यास्त सिद्ध्या सं सिद्ध्यास्व सिद्ध्यास्म, एवं रीत्या अत्र च रूपाणि भवन्ति। सम्यक्। आशीलिङ्गपि जातः। इदानीम् अस्ति तत्र अग्रिमः लुङ्लकारः। स च आर्धधातुकलकारः वर्तते। अतः तत्र इडागमस्य प्रसङ्गः वर्तते, इडागमस्य विकल्पप्रसङ्गोऽपि वर्तते। सम्यक्। तत्र ये ये विशेषाः सन्ति तान् विशेषान् व्याख्यां पुरस्कृत्य वयम् अग्रिमे पाठे द्रक्ष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। आम्। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं स्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतराम्
पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च भुवादिप्रकरणस्य अस्माकं क्रमे एषः षष्टितमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।